मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। पुनरेकवारं भवतां समेषां प्रौढमनोरमायाः कारकप्रकरणस्य पाठेऽस्मिन् स्वागतम् अभिनन्दनम्। बहुदिनेभ्यः अस्माभिः सर्वैः शाब्दबोधप्रक्रिया मनोरमा ग्रन्थसन्दर्भे पठ्यते। पुनरेकवारं सा शाब्दबोधप्रक्रिया अग्रे प्रचलन्ती विद्यते। इदानीं गतदिने अस्माभिः तावत् एकं वाक्यम् अधीतं, यो अश्वमेधेन यजते स ब्रह्महत्यां तरति। अस्माद् वाक्यात् सामान्यतः प्रथमान्तार्थ मुख्य विशेषकः शाब्दबोधः प्रतीयते इति आक्षेपः आसीत्। तन्निराकरणं वैयाकरणैः हरिदीक्षितैः कृतं। वस्तुतः अत्रापि अस्माभिः धात्वर्थ मुख्य विशेषकः एव शाब्दबोधः अङ्गीक्रियते। यत्कर्तृका तत्र यत्कर्तृका यागक्रिया अश्वमेध यागक्रिया तत्कर्तृका ब्रह्महत्या कर्मक तरण क्रिया एवंच क्रिया मुख्य विशेषकः एव शाब्दबोधः। पुनः यागकर्ता एव तरणकर्ता इति प्रतीतिस्तु यत्तदोः नित्यसम्बन्धात् जायते। एवं उत्तरं दत्तमासीत्। पुनरेकवारं मूलग्रन्थमादाय विचारः प्रवर्तते। तदेव वाक्यं वर्तते, पश्य मृगो धावतीति। अत्र वैयाकरणाः वदन्ति, मृगकर्तृकं यद्धावनं तद्धावनं दृशिक्रियायां विशेषणं भवति कर्मत्वेन। कर्मतया धावनं दृशिक्रियायां विशेषणं, किन्तु तस्य कर्मत्वस्य भानं कथं भवति, कया रीत्या भवति इत्यत्र कश्चन मतभेदः मूले प्रतिपादितः। तत्र मतद्वयं मूले दत्तम्। एकस्तावत् पक्षः शब्दाध्यारपक्षः, अपरस्तावत् पक्षः अर्थाध्यारवादः। शब्दाध्यारवादे कर्मत्वं तावत् संसर्गतया एव प्रतीयते इति मूले उक्तमासीत्। कुतः? अपदार्थत्वात्। यतो हि शब्दाध्यारवादीनां नैयायिकानां मतमिदं, यस्य अर्थस्य पदजन्यो उपस्थिति विषयत्वं स एव अर्थः प्रकारतया भासते। यस्य अर्थस्य पदजन्य प्रतीति विषयत्वं नास्ति सः अर्थः संसर्गतया एव भासते इति मतं तेषां वर्तते। अतः इदानीं पश्य मृगो धावति इत्यत्र धावनस्य कर्मत्वेन दृशिक्रियायाम् अन्वये कर्मत्ववाचिकायाः द्वितीयायाः अत्र अध्याहारः वक्तुं न शक्यते। कुतः? अयोग्यत्वात्। एतावता शब्देन प्रतीयमानं कर्मत्वं नास्तीति कृत्वा कर्मत्वं तन्मते शब्दाध्यारवादमते संसर्गतया एव प्रतीयते इति मूले उक्तमासीत्। यैस्तावत् वैयाकरणैः अर्थाध्यारवादः अङ्गीक्रियते। अर्थाध्यारवादः नाम तत्र पदार्थबोधनेच्छया पदैकदेशस्य प्रयोगः अथवा वाक्यार्थबोधनेच्छया वाक्यैकदेशस्यापि प्रयोगः। अतः कर्मत्वांशेऽपि वाक्यस्य यदा शक्तिः अङ्गीक्रियते तदा कर्मत्वस्य शक्तिभाष्यत्वात् शक्तिज्ञानाधीनोपस्थितिविषयत्वात् कर्मत्वं पदार्थः। पदार्थस्तावत् वैयाकरणानां मते यथा प्रकारतया भासते तथैव संसर्गतयापि भासते। अतएव अर्थाध्यारवादे वैयाकरणमते कर्मत्वम् इह संसर्गतयापि प्रतीयते प्रकारतयापि प्रतीयते इति मूले प्रतिपादितमासीत्। मूलग्रन्थमादाय शब्दरत्नकारः इदानीं काञ्चित् शङ्कां समुपस्थाप्य उत्तरं ददाति। तत्र मूले लिखितमासीत्, शब्दाध्यारवादे कर्मत्वं संसर्ग एव न तु प्रकारः अपदार्थत्वात्। अर्थात कर्मत्वे
पदार्थत्वाभावः वर्तते। यत्र यत्र पदार्थत्वाभावः तत्र तत्र संसर्गत्वमेव भवति, प्रकारत्वं न भवति। एवं काचित् व्याप्तिः तेषां वर्तते। किन्तु अत्र सन्देहः भवति, पदार्थत्वं नाम किं? यथा पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन। अत्र यादृशं पदार्थत्वम् अङ्गीक्रियते तादृशमेव पदार्थत्वम् अत्रापि अस्ति किम्? यतः तत्र पदार्थत्वं नाम पदनिष्ठ शक्ति ज्ञानाधीनो उपस्थितिय विशेष्यता आश्रयत्वम्। यथा नीलो घटः, अस्मिन् वाक्ये नीलपदम् अथ च घटपदं वर्तते। तत्र नीलपदनिष्ठ शक्ति ज्ञानाधीनो उपस्थितीय विशेष्यता आश्रयः नीलत्व विशिष्टं द्रव्यं, नीलत्व विशिष्टः पदार्थः। अतः नीलपदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विशेष्यः यः नील पदार्थः, नीलरूपः अर्थः स एव पदार्थः भवति। पुनश्च घटपदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विषयत्वं घटे घटत्वे समवाये त्रिषु वर्तते। किन्तु घटपदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विशेष्यत्वं विशेष्यताश्रयत्वं घटेव वर्तते, घटत्वे नास्ति। अतः घटः पदार्थः, नीलः पदार्थः, नीलत्वं घटत्वम् एतद्द्वयं पदार्थः न भवति इति भवद्भिः ज्ञातचरमिदम्। अतः पदार्थत्वं नाम पदजन्योपस्थिति विशेष्यत्वम् एवं पदार्थत्वम् अन्यत्र श्रुतम्। ईदृशं पदार्थत्वम् अङ्गीक्रियते तदा अयं ग्रन्थः न संगच्छते। कुतः? पश्यतु, घटपदेन घटत्व विशिष्टस्य घटस्य उपस्थितिर्भवति। अत्र घटत्वं तावत् घटे प्रकारतया भासते, किन्तु घटत्वं घटपदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विशेष्य नास्ति, अपितु घटपदनिष्ठ शक्ति ज्ञानाधीनो उपस्थितीय प्रकारता आश्रयः वर्तते। अर्थात घटपदजन्यायाम् उपस्थितौ घटत्वं तावत् विशेष्यतया न प्रतीयते, अपितु प्रकारतया एव प्रतीयते। किन्तु घटपदजन्य उपस्थितीय विशेष्यत्व रूप पदार्थत्वस्य अभावेपि घटत्वं तावत् घटपदजन्य बोधे प्रकारतया प्रतीयते। अतः पदार्थत्वाभावः प्रकारत्वाभावस्य प्रयोजकः भवितुं नार्हति। कीदृशस्य पदार्थत्वस्य अभावः? तदा उच्यते पदजन्य प्रतीति विशेष्यत्वाभावः, अर्थात पदजन्यो उपस्थिति विशेष्यत्वाभावः। ईदृशः पदार्थत्वाभावः प्रकारत्वाभावस्य प्रयोजकः नास्ति। कुतः? घटः पटः इत्यादिषु स्थलेषु घटत्वे पटत्वे तादृशस्य पदार्थत्वस्य अभावः वर्तते, किन्तु प्रकारत्वाभावः नास्ति। प्रकारत्वं तु अस्माभिः दृश्यते। अतएव इदानीं व्याचष्टे हरिदीक्षितः अत्र संदर्भे पदार्थत्वं नाम पदजन्यो उपस्थिति विशेष्यत्वं नास्ति, अपितु अत्र पदार्थत्वं नाम पदजन्यो उपस्थिति विषयत्वम्, अर्थात पदनिष्ठ शक्ति ज्ञानाधीना या उपस्थितिः तस्याः उपस्थितेः विषयः यः भवति स एव पदार्थः। तस्य पदार्थस्य प्रकारतया विशेष्यतया वा भानं भवति। अर्थात इदमेव अत्र वक्तव्यमस्ति, यः शब्दार्थः भवति, शब्दार्थः नाम पदार्थः नाम अर्थात पदेन यस्य उपस्थितिर्भवति, केन रूपेण उपस्थितिः इति न वक्तव्यम्। प्रकारतया उपस्थितिः, विशेष्यतया वा उपस्थितिः, पदनिष्ठ शक्ति विषयत्वं यस्य वर्तते स एव अत्र पदार्थः। तस्य तावत् प्रकारतयापि भानं भवति, न तु प्रकृते पदार्थत्वं नाम पदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विशेष्यत्वम्। प्रकृते पदार्थत्वं नाम पदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विषयत्वम्। यत्र च अर्थे पदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विषयत्वं नास्ति तत्र प्रकारत्वं नास्ति। तस्य तु संसर्गतया एव प्रतीतिः। पश्य मृगो धावति इत्यत्र शब्दाध्यारवादे
कर्मत्ववाचिकायाः विभक्तेः अध्याहारः कर्तुं न शक्यते। अतः पदनिष्ठ शक्तिज्ञानाधीनो उपस्थिति विषयत्वं कर्मत्वे नास्तीति कृत्वा कर्मत्वं तावदत्र संसर्गतया एव प्रतीयते अपदार्थत्वात् न तु प्रकारतया इति शब्दाध्यारवादस्य मतमिदं प्रथमम् उपात्तं मूले। तदेव भक्ति अपदार्थत्वादिति तन्नये नाम नैयायिकानां नये शब्दाध्यारवादीनां नये पदजन्यो उपस्थिति विषयस्यैव प्रकारत्व विशेष्यत्व स्वीकारात्। अर्थात पदजन्यो उपस्थिति विषयः यह अर्थः भवति स एव अर्थः शाब्दबोधे प्रकारः भवति विशेष्यो वा भवति। यथा संसर्गतावादिनये नीलो घटः इत्यत्र नीलपदेन नीलपदार्थस्य उपस्थितिः, घटपदेन घटपदार्थस्य उपस्थितिः, नीलपदजन्यो उपस्थिति विषयः नीलपदार्थः, घटपदजन्यो उपस्थिति विषयः घटपदार्थः, अतः नीलपदार्थः प्रकारः, घटपदार्थः विशेष्यः। अभेदस्तावत् न केनापि शब्देन उपस्थाप्यते। पदजन्यो उपस्थिति विषयः अभेदः नास्ति, अपितु आकांक्षा विषयः अभेदः। अतएव एतन्मते संसर्गतावादी मते अभेदस्तावत् संसर्गतया एव प्रतीयते, प्रकारतया विशेष्यतया वा न प्रतीयते। किंतु प्रकारतावादिनये अभेदस्तावत् सुविभक्तया उपस्थाप्यते। सुपदनिष्ठ शक्तिज्ञानाधीनो उपस्थिति विषयः अभेदः भवति प्रकारतावादे। अतएव अभेदः तन्मते संसर्गतया न प्रतीयते अपितु प्रकारतया एव प्रतीयते। एवं तत्र स्थितिः नैयायिकानां वर्तते। एवमेव घटः इत्यत्र घटत्वं घटः घटत्वं तावत् यद्यपि पदार्थः पदार्थेन निवेति इत्यत्र यादृशः पदार्थः तादृशः पदार्थः नास्ति, किन्तु घटपदजन्यो उपस्थिति विषयः यथा घटः वर्तते तथैव घटत्वमपि अस्ति। अतः घटत्वं प्रकारतया भासते। किन्तु यस्य अर्थस्य पदजन्यो उपस्थितिर्नास्ति सः अर्थः नैयायिकानां मते शब्दाध्यारवाद मते तावत् संसर्गतया एव भासते न तु प्रकारतया भासते इति स्थितिः। मनमते वैयाकरणानां मते तु यह अर्थः पदजन्यो उपस्थिति विषयः सः प्रकारोपि भवितुमर्हति, विशेष्योपि भवितुमर्हति, संसर्गोपि भवितुमर्हति। किन्तु यस्य अर्थस्य तावत् पदेन उपस्थितिर्नास्ति, पदजन्यो उपस्थितिर्नास्ति, स तावत् संसर्ग एव भवति, प्रकारः विशेष्यः वा सः अर्थः न भवति। यान भेदः नैयायिकानां मते पदजन्यो उपस्थिति विषयः प्रकार एव भवति, विशेष्य एव भवति। मनमते पदजन्यो उपस्थिति विषयः अर्थः यथा प्रकारः विशेष्यः तथैव संसर्गः अपि भवति। किन्तु वैयाकरणानां मतेपि यस्य अर्थस्य पदजन्यो उपस्थितिर्नास्ति स अर्थः तावत् संसर्गतया एव भासते न तु प्रकारतया न वा विशेष्यतया। इयं स्थितिर्वर्तते। तदेव वदति तन्नये पदजन्यो उपस्थिति विषयस्यैव प्रकारत्व विशेष्यत्व स्वीकारात्। शब्दाध्यारवादिनये नैयायिकानां मते पदजन्यो उपस्थिति विषयः यः भवति तस्य प्रकारत्वमेव भवति, विशेष्यत्वं वा भवति, संसर्गत्वं न भवति। पश्य मृगो धावति इत्यत्र कर्मत्वं पदजन्यो उपस्थिति विषयः शब्दाध्यारवादे नास्ति। अतः कर्मत्वं तावत् संसर्गतया एव प्रतीयते, प्रकारतया विशेष्यतया वा न प्रतीयते। कुतः अत्र कर्मत्ववाचिकायाः सुविभक्तेः सुपपदस्य अध्याहारः असंभवः। अध्याहारः कर्तुमेव न शक्यते। अतः कर्मत्वं तावत् पदजन्यो उपस्थिति विषयः न भवति इति कृत्वा इदानीं शब्दाध्यारवादे कर्मत्वं तावत् संसर्गतया एव भासते। तदेव वदति तन्नये पदजन्यो उपस्थिति विषयस्यैव प्रकारत्व विशेष्यत्व स्वीकारात्। पदाध्यारस्य अत्र नाम पश्य मृगो धावति इत्यत्र असंभवादिति भावः। अर्थाध्यारवादे तु मूले उक्तम् अर्थाध्यारवादे प्रकारत्वेपि इष्टापत्तिः। अर्थात् अस्माकं अर्थाध्यारवादीनां
वैयाकरणानां नये पश्य मृगो धावत् इत्यत्र धावनदर्शनयोः यत् कर्मत्वं तस्य कर्मत्वस्य प्रकारतयापि भानं संसर्गतयापि भानं कुतः वाक्यैकदेशन्यायेन पश्य मृगो धावति इति वाक्यस्यैव मृगकर्तृक धावन कर्मकं दर्शनम इति विशिष्टे अर्थे शक्ति अंगीक्रियते एवंच वाक्यनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विषयत्वं कर्मत्वे वर्तते अतः कर्मत्वं तावत् शक्ति भाष्यत्वात् पदार्थः भवति यस्तावत् पदार्थः वैयाकरणानां मते तत्र तिस्रः विषयताः भवितुम् अर्हन्ति तिस्रः नाम तत्र प्रकारत्वमपि वक्तुं शक्यते विशेष्यत्वमपि वक्तुं शक्यते अथ च संसर्गत्वमपि वक्तुं शक्यते अतः मन्मते कर्मत्वं तावत् पदार्थः पदार्थश्चेत् यथा प्रकारतया भासते तथैव संसर्गतयापि भासते उभयथापि भानं वैयाकरणाः पदार्थस्य अंगीकुर्वन्ति अतः पश्य मृगो धावत् इत्यत्र अर्थाध्यारवादिनये वैयाकरणानां नये कर्मत्वं तावत् संसर्गतया अथवा प्रकारतया उभयथापि तत्र तस्य प्रकार कर्मत्वस्य भानं भवितुम् अर्हति इति वैयाकरणः मूले उक्तमासीत् तद् व्याख्यानं कुरुते प्रकारत्वेपि अपि न तत्र मूले एवं प्रतीयते तत्र कर्मत्वं तावत् अर्थाध्यारवादे संसर्गतया प्रकारतया उभयथा प्रतीयते किन्तु अपीति पदेन शब्दरत्नकारः तृतीयं भाष्य सम्मतं मतम् उपस्थापयति अत्र मतत्रयम् इदानीम् आगतं मतद्वयं भवद्भिः पूर्वं ज्ञातं शब्दाध्यारवादे नैयायिकानां मते कर्मत्ववाचिकायाः शुभविभक्तेः अध्याहारस्य असम्भवात् कर्मत्वं तावत् अपदार्थः अपदार्थस्य कर्मत्वस्य संसर्गतया एव भानं सर्वेषां मतं किन्तु वाक्यैकदेशन्यायेन यदा कर्मत्वं पदार्थः तदा पदार्थस्य वैयाकरणानां मते यथा प्रकारत्वं तथैव संसर्गत्वमपि अतः पदजन्यप्रतीति विषयत्वात् पदार्थत्वात् वैयाकरणानां मते कर्मत्वं तावत् प्रकारतयापि भासते संसर्गतयापि भासते इति प्रतिपादितम् अपरं मतम् इदानीं प्रतिपादयति शब्दाध्यारः भवेत् अर्थाध्यारो वा भवेत् सर्वेषां मते कर्मत्वं संसर्गतया एव प्रतीयते इति भाष्यकारमतम् कथं यत्र शब्दः नास्ति तत्र तु संसर्गतया भानं क्रियते एव इति उक्तमेव किन्तु विभक्ति विषये किञ्चित् नूतनं मतं भगवता भाष्यकृता प्रतिपादितं भाष्यकारः एकत्र वक्ति किं वक्ति राज्ञः पुरुषः इत्यत्र राजपुरुषपदार्थयोः यस्तावत् अभिसम्बन्धः स्वस्वामिभावसम्बन्धः तद्वाचिका यथा षष्ठी भवति तथैव कष्टं श्रितः इत्यत्र कष्टपदार्थस्य तत्र क्रियायां श्रित इत्यत्र क्रियायां यस्तावत् क्रियाकर्मभावसम्बन्धः तद्वाचिका द्वितीया भवति अर्थात् इदानीं राज्ञः पुरुषः इत्यत्र सम्बन्धवाचिका षष्ठी कष्टं श्रितः इत्यत्र क्रियाकर्मसम्बन्धवाचिका द्वितीया अर्थात् विभक्त्या उपस्थापितः स्वस्वामिभावः क्रियाकर्मभावो वा सम्बन्धतया प्रतीयते सम्बन्धस्य वाचिका विभक्तिः इति अस्माद् भाष्यात् प्रतीयते यतो हि साक्षादेव ब्रूते भगवान् भाष्यकारः राजपुरुषयोः यस्तावत् अभिसम्बन्धः तद्वाचिका षष्ठी सम्बन्धवाचिका षष्ठी तथैव कष्टं श्रितः इत्यत्रापि सम्बन्धवाचिका षष्ठी अस्मात् इदम् अवगम्यते विभक्ति उपस्थाप्यः स्वस्वामिभावः क्रियाकर्मभावो वा तत्र विभक्तिवाच्यत्वेपि संसर्गतया एव प्रतीयते अतः अत्र वदति किं वदति सर्वपक्षेन शब्दाध्यारवादः अर्थाध्यारवादो वा तत्र विभक्त्या उपस्थापितः अर्थः संसर्गतया एव प्रतीयते अतः तृतीयं मतमिदम् आगतं पूर्वम् एकं मतं संसर्गतया एव प्रतीयते
द्वितीये मते संसर्गतया प्रकारतया वा प्रतीयते, तृतीयमिदं मतं संसर्गतया एव सर्वमते विभक्त्यर्थस्य प्रतीतिः इति भाष्यात् अवगम्यते। तदेव वक्ति अपि न सर्वपक्षे विभक्त्यर्थस्य संसर्गत्वमिति समर्थसूत्र षष्ठीसूत्र भाष्योक्तः सिद्धान्तः सूचितः। अर्थात् समर्थः पदविधिः शेषे षष्ठी इति सूत्रद्वये यस्तावत् सिद्धान्तः कस्तावत् सिद्धान्तः सर्वपक्षे शब्दाध्यार पक्षः भवेत् अर्थाध्यार पक्षो वा भवेत् सर्वस्मिन् पक्षे विभक्त्यर्थः संसर्गतया एव प्रतीयते न तु प्रकारतया। अयमपि पक्षः अपि शब्देन अत्र मूलकृता भट्टोजि दीक्षितेन संसूचितः भाति। अतएव सर्वपक्षे इत्यस्य विवरणं करोति। इदानीं ग्रन्थकारः सर्वपक्षे शब्दाध्यार अर्थाध्यार उभय पक्षे इत्यर्थः। अत्र भैरव मिश्रः भैरवी टीकायां लिखति सर्वपक्षेनां शब्दाध्यार अर्थाध्यार उभय पक्षे इत्यर्थः। एवञ्च तृतीयम् इदं मतम् अत्र भाति। तदेव वक्ति अपि न सर्वपक्षे विभक्त्यर्थस्य संसर्गत्वमिति समर्थसूत्र षष्ठीसूत्र भाष्योक्तः सिद्धान्तः सूचितः। शब्दोपस्थितस्यापि संसर्गत्वं षष्ठ्यां सर्वैरङ्गीकृतमेव इति वृद्धैः युक्तिमपि ददाति। वृद्धानां तत्र सम्मतिमपि तत्र वक्ति। किं वक्ति? शब्दोपस्थितस्यापि संसर्गत्वं षष्ठ्यां सर्वैः अङ्गीकृतमेव वृद्धैः। तत्र द्वितीयादिषु विवादः वक्तुं शक्यते, किन्तु राज्ञः पुरुषः इत्यादिषु षष्ठ्यां षष्ठिविषये षष्ठ्या उपस्थापितस्य शब्दोपस्थापितस्य अर्थस्य स्वस्वामी भावादि संबंधस्य संसर्गत्वं सर्वैरपि वृद्धैः अङ्गीकृतमेव। सर्वैरपि प्रामाणिकैः आचार्यैस्तावत् षष्ठ्यर्थस्य संसर्गत्वम् अङ्गीकृतमेव। अतः यथा राज्ञः पुरुषः इत्यादौ षष्ठ्यर्थस्य संसर्गत्वं शब्दोपस्थितस्य शब्दनिष्ठ ज्ञानाधीनोपस्थिति विषयस्य शब्दः नाम अत्र ङस् प्रत्ययः तन्निष्ठा या शक्तिः तज्जन्या या उपस्थितिः तादृश उपस्थिति विषयस्य शब्दार्थस्य स्वस्वामी भावादि संबंधस्य संसर्गत्वमेव अङ्गीक्रियते न तु प्रकारत्वम्। अतः शब्दोपस्थितस्यापि षष्ठ्यर्थस्य यथा संसर्गत्वं तथैव अन्यस्यां द्वितीयादि विभक्तावपि शब्दोपस्थितस्य क्रियाकर्मादि भाव रूपस्य संबंधस्य संसर्गत्वम् अङ्गीक्रियते। शब्दोपस्थितस्यापि संसर्गत्वं षष्ठ्यां सर्वैरङ्गीकृतमेव इति वृद्धैः। फलस्यापि मूले एका पंक्तिरागता। एकः दृष्टान्तः प्रदत्तः। पश्य मृगो धावति इत्यत्र धावनस्य दृशिक्रियायां यदा अन्वयः भवति तदा कर्मत्वं संसर्गतयापि प्रतीयते प्रकारतयापि प्रतीयते। शब्दाध्यारवादे संसर्गतया प्रतीतिः अर्थाध्यारवादे उभयथा प्रतीतिः इति मूले उक्तमासीत्। तद्वदेव पचति इत्यत्रापि फलस्यापि मतभेदेन व्यवस्था। अत्र फलस्य अर्थात् पच धातुना विक्लित्ति रूपं फलम् अधिश्रयणादि व्यापारश्च अत्र उच्यते। तत्र विक्लित्ति रूपस्य फलस्य पच धात्वर्थे व्यापारे अन्वयः द्वेधा अङ्गीकृतः। अनुकूलत्व रूपः संबंधः अस्माभिः सर्वैः ज्ञायते एव, नात्र संशीतिलेशः। किन्तु विक्लित्ति रूपस्य फलस्य पच धात्वर्थे व्यापारे कर्मत्व संबंधेनापि अन्वयः अङ्गीकृतः। तच्च कर्मत्वम् अत्र कथं भासते इति प्रश्नः। संसर्गतया भासते आहोस्वित् प्रकारतया भासते इति अत्र जिज्ञासा भवति। तत्र अत्रापि यथा पश्य मृगो धावति इत्यत्र धावनस्य दृशिक्रियायां संसर्गतया अन्वयः कुतः शब्दस्य अध्याहारः अत्र कर्तुं न शक्यते इति कृत्वा। अतः शब्दाध्यारवादे नैयायिकानां मते पश्य मृगो धावति इत्यत्र
कर्मत्वं संसर्गतया प्रतीयते। अर्थाध्यारवादे कर्मतया प्रतीतिः, अतः बोधद्वयमपि पूर्वम् अस्माभिः प्रतिपादितं। संसर्गतावादिनये बोधः भवति कर्मत्वसम्बन्धेन धावन विशिष्टं दर्शनम्, प्रकारतावादिनये अत्र बोधः भवति धावन कर्मकं दर्शनम्। एवं प्रकारेण बोधः करणीयः। प्रकृतेपि संसर्गतावादिनये शब्दाध्यारवादिनये कर्मत्वसम्बन्धेन विक्लित्य विशिष्टः व्यापारः एवं बोधः। यस्य मते तावत् कर्मत्वं प्रकारतया भासते तन्मते विक्लित्ति कर्मिका भावना, विक्लित्ति कर्मकः व्यापारः एवं रूपेण कर्मत्वं तावत् प्रकारतया भासते इति स्थितिः मूले उक्तमासीत्। अर्थात् पश्य मृगो धावत् इत्यत्र यथा धावनस्य संसर्गतया प्रकारतया मतभेदेन भानं भवति तद्वदेव पचति इत्यत्र इत्थमेव मतभेदेन फलस्यापि व्यवस्था भवति। अर्थात् शब्दाध्यारवादनये धात्वर्थः फलं कर्मत्वेन यदा अन्वेति कर्मत्वं तावत् संसर्गतया भासते। अर्थाध्यारवादे कर्मत्वम् अत्र प्रकारतया भासते। विक्लित्ति कर्मिका भावना, विक्लित्ति कर्मिका क्रिया, विक्लित्ति कर्मकः व्यापारः एवं रूपेण भानं। संसर्गता पक्षे कर्मत्व संबंधेन विक्लित्ति विशिष्टा भावना एवं रूपेण अत्र बोधः भवति। अतः मूले लिखितमासीत् फलस्यापि अपीति पदं दत्तमासीत्। अपीति पदस्य किं रहस्यं? शब्दरत्नकारः वदति फलस्यापीति अपिना पक्वः इत्यादौ व्यापारस्य संग्रहः, तत्र तस्य फलं प्रति विशेषणत्वात्। भवद्भिः ज्ञायते एव प्राचां मते किं भवति? प्राचां मते कर्तृप्रत्ययस्थलं भवेत्, कर्म प्रत्ययस्थलं वा भवेत्, उभयत्रापि तिङन्तस्थले तत्र व्यापार मुख्य विशेष्यकः शाब्दबोधः। किन्तु नव्यानां वैयाकरणानां मते कर्तृप्रत्ययस्थले व्यापार मुख्य विशेष्यकः शाब्दबोधः, कर्म प्रत्ययस्थले फल मुख्य विशेष्यकः शाब्दबोधः। किन्तु नव्यानां मतं युक्ततरं भाति। कुतः? प्राचीनैः वैयाकरणैरपि कृदन्तस्थले कर्म प्रत्ययस्थले विशेष्य विशेषण भावस्य वैपरीत्यम् अंगीकार्यमेव भवति। यथा पच्यते ओदनः इत्यत्र यथा कथञ्चित् व्यापारस्य प्राधान्यं वक्तुं शक्यते। किन्तु पक्वः तण्डुलः इत्यत्र नान्या गतिः। अत्र धात्वर्थस्य फलस्यैव प्राधान्यं तैरपि चिरन्तन वैयाकरणैरपि अवश्यं वाच्यं। कुतः? पक्वः तण्डुलः इत्यत्र पचधात्वर्थः विक्लित्तिः विशेष्या भवति। व्यापारस्तावत् जन्यत्व संबंधेन विशेषणम्, एवञ्च पचधात्वर्थः व्यापारजन्या विक्लित्तिः। विक्लित्तिस्तावत् समवाय संबंधेन तप्रत्ययार्थे कर्मणि आश्रये अन्वेति। एवञ्च व्यापारजन्य विक्लित्त्याश्रयः पक्व शब्दात् बोधः जायते। पुनः पक्व पदार्थस्य व्यापारजन्य विक्लित्त्याश्रयस्य अभेद संबंधेन तण्डुल पदार्थे अन्वयः भवति। एवञ्च व्यापारजन्य विक्लित्त्याश्रया भिन्नः तण्डुलः इति शाब्दबोधः जायते। अत्र किं भवति? पचति इत्यत्र यथा विक्लित्ति रूपं फलम् अनुकूलत्व संबंधेन कर्मत्व संबंधेन भावनायां व्यापारे अन्वेति, तथैव पक्वः इत्यत्र धात्वर्थः व्यापारः विक्लित्ति रूपे फले विशेषणं भवति। केन संबंधेन? तदा जन्यत्वं कर्तृत्वं च, अर्थात् व्यापारः फलं प्रति कर्ता भवति, अथ च फलस्य जनकः व्यापारः। अतः जन्यत्व संबंधेन कर्तृत्व संबंधेन धात्वर्थः व्यापारः फलं प्रति विशेषणं भवति। अतएव मूले उक्तं फलस्यापि अपिना पक्वः तण्डुलः इत्यत्र व्यापारस्यापि पचधात्वर्थे विक्लितौ विशेषणता। केन संबंधेन विशेषणता? जन्यत्व संबंधेन कर्तृत्व संबंधेन च। कर्तृत्वस्यापि पक्षद्वये संसर्गतया प्रकारतया वा भानं वक्तव्यम्। तत्र शब्दाध्यारवादने कर्तृत्वं तावत् संसर्गतया एव भासते। अर्थाध्यारवादने तत्र कर्तृत्वं
प्रकारतयापि प्रतीयते संसर्गतयापि प्रतीयते। अर्थात पक्वः इत्यत्र द्वेधा बोधः भवितुमर्हति। व्यापारजन्या विक्लित्तिः व्यापारकर्तृका विक्लित्तिः। यथा पचत् इत्यत्र विक्लित्तिजनकः व्यापारः विक्लित्तिकर्मकः व्यापारः अथवा कर्मत्व संबंधेन विक्लित्तिविशिष्टः व्यापारः, तद्वत् पक्वः इत्यत्रापि व्यापारजन्या विक्लित्तिः व्यापारकर्तृका विक्लित्तिः कर्तृत्व संबंधेन व्यापार विशिष्टा विक्लित्तिः एवं रूपेण शाब्दबोधः अत्रापि मतभेदेन वक्तुं शक्यते। अपिना मूलकारः अत्र सूचयति माम्। यद्यपि व्यापारस्य यदा कर्तृत्वं तदा तद्विशेषणं यद् भवति तत्र प्रथमा भवति तृतीया भवति का विभक्तिर्भवति इत्यत्र महान् मतभेदः। अहं चिन्तयामि क्रियाविशेषणानां कर्मत्वं क्लीबत्वं चेति विषये एकस्मिन् दिने घण्टाद्वयस्य व्याख्यानं भवेत्। घण्टाद्वयं व्याख्यानं भवेत्। कुतः? तत्र फलस्य यदा विशेषणता तदा द्वितीया, व्यापारस्य कैश्चित् विशेषणत्वम् अङ्गीक्रियते अथापि तत्र प्रथमा क्वचित् तृतीया भवति न वा इति महान् भेदः। ग्रन्थानां परस्परं संगतिः असंगतिर्वा तत्र विलोक्यते। यदा क्रियापदेन व्यापारः गृह्यते तद्विशेषणत्वं यदा अस्माभिः अङ्गीक्रियते, किन्तु मन्दं गच्छति अत्र मन्दपदार्थः नैव फले विशेषणम् अपितु गमनक्रियायां व्यापारे विशेषणम्। अतः व्यापार विशेषणत्वं तदा प्रथमायाः एकवचनम् इति अङ्गीकृतं बहुभिः, किन्तु तत्र महान् कलहः सकलहः एकस्मिन् दिने अस्माभिः उच्यते। अत्र भैरवी टीकायां किं किं प्रतिपादितं तत्तु मया गतदिने प्रतिपादितम्, अतः अग्रे अहम् अत्र चलामि। अपिना पक्वः इत्यादौ व्यापारस्य संग्रहः तत्र तस्य नाम व्यापारस्य फलं प्रति विशेषणत्वात्। अत्रापि एकं तत्त्वं वर्तते। भो अयं हरिदीक्षितस्य ग्रन्थः। हरिदीक्षितः कथं वदति व्यापारः फलं प्रति विशेषणं, यतो हि नव्यानां मते विशिष्टे शक्तिः अङ्गीक्रियते, न तु तत्र पृथक् पृथक् फलस्य उपस्थितिः व्यापारस्य वा उपस्थितिः। किन्तु अत्रत्यः भैरवी ग्रन्थः यदा पर्यालोच्यते तदा इदं भाति वैयाकरणानां मते तत्र पक्षत्रयं प्राप्यते। एकः पक्षः तत्र कः वर्तते? एकः पक्षः वर्तते फलस्य व्यापारस्य पृथक् उपस्थितिः। आख्यात स्थले व्यापार मुख्य विशेष्यक एव शाब्दबोधः। अपरः पक्षः भाति फलस्य व्यापारस्य च पृथक् उपस्थितिसत्त्वेपि कर्तृप्रत्ययस्थले व्यापारस्य मुख्य विशेष्यता कर्म प्रत्ययस्थले फलस्य मुख्य विशेष्यता। अन्यथा अस्य शब्दरत्नस्य विशिष्ट शक्तिवादे संगतिर्न भवति। अतएव तृतीयं पक्षम् उपस्थापयति भैरवमिश्रः। विशिष्ट शक्तिवादीनां नव्यानां मतमपि वर्तते, किन्तु अयं शब्दरत्न ग्रन्थः यद्यपि नव्य ग्रन्थः किन्तु अस्य ग्रन्थस्य तदा एव संगतिर्भाति यदा फलव्यापारयोः पृथक् उपस्थितिः। अतएव पचत् इत्यत्र विक्लित्तिरूपस्य फलस्य कर्मत्व संसर्गेण व्यापारे अन्वयः अर्थाध्यारवादे प्रकारतयापि भानं। पक्वः तण्डुलः इत्यत्र व्यापारस्यापि तथा अन्वयः कर्तृत्व संबंधेन तत्र व्यापार विशिष्टं फलम् अयं बोधः तदा एव संभवति। ईदृशः अन्वयः तदा एव संभवति यदा नव्यानां मतेपि फलव्यापारयोः पृथक् उपस्थितिर्भवेत् इति स्तुधियः भवन्तः सर्वे विचारयन्तु। पक्षम् अमुं सूचयति भैरवमिश्रः। यदि विशिष्टशक्तिवादीनां नव्यानां मतं स्वीकुर्मः तदा कर्तृत्वं कर्मत्वं वा संसर्गतया नैव भासते। कथं संसर्गतया भानं भवेत्? कथम एवं प्रकारेण कदाचित् प्रकारतया कदाचित् संसर्गतया एवं कथनं नैव युज्यते। एवं मम भाति भवद्भिरपि अत्र दृष्टिर्देया। अपिना पक्वः इत्यादौ व्यापारस्य संग्रहः तत्र अर्थात् पक्वः तण्डुलः इत्यत्र तस्य नाम व्यापारस्य फलं प्रति विशेषणत्वात्। इत्थमेव इति पंक्तिर् अत्र भवन्तः पश्यन्तु। एका बालिका दिनद्वयात् प्राक् मां प्रति प्रश्नं कृतवती। इत्थम् इत्यस्य कुत्र अन्वयः? यथा मूले लिखितमासीत्, भवद्भिः सर्वैः अत्र अवश्यं श्रोतव्यं। मूले लिखितमासीत् पचत् इत्यादौ धातूपात् फलस्यापि इत्थमेव मतभेदेन व्यवस्था। इत्थमेव
अर्थात पश्य मृगो धावति इत्यत्र धावनस्य शब्दाध्यारवादे यथा कर्मत्वस्य संसर्गतया भानम अर्थाध्यारवादे प्रकारतया संसर्गतया उभयथापि भानम तदवदेव पचत इत्यादौ विक्लिप्ति रूपस्य फलस्य शब्दाध्यारवादे संसर्गतया भानम अर्थाध्यारवादे प्रकारतयापि भानम इति मतभेदेन व्यवस्था इति भाति। किन्तु सा प्रश्नं कृतवती इत्थम् एव इत्यस्य कुत्र अन्वयः कस्य इदं विशेषणं तया एकस्याः टीकायाः पंक्तिरपि अस्माकं कृते प्रेषिता। आदौ यदा दर्शनं मया कृतं पंक्तेः तदा मया चिन्तितं किं लिखति ग्रन्थकारः, किन्तु वस्तुतः भावप्रकाशे अस्य ग्रन्थस्य सम्यग् विस्फोरणं कृतं वर्तते। इत्थमेव इत्यस्य तत्र व्यवस्था इत्यत्र विशेषणत्वं मतभेदेन वा इत्यत्र विशेषणत्वं प्रसंगाद अहं वच्मि। तत्र भावप्रकाशे सन्देहः कृतः इत्थमेव मतभेदेन एवं अन्वयः अथवा मतभेदेन इत्थमेव व्यवस्था, अतः इत्थमेव यत् पदं तत् पदं कस्य विशेषणं, व्यवस्थायाः विशेषणं मतभेदेन इत्यस्य वा विशेषणं। तदा विकल्पः कृतः इत्थमेव इति व्यवस्था इत्यस्य विशेषणं तदा समानाधिकरणं विशेषणं व्यधिकरणं वा विशेषणं। समानाधिकरणं विशेषणं यदा भवति तदा अर्थः भवति एवं प्रकारिका व्यवस्था मतभेदेन भवति। पश्यन्तु भवन्तः, मतभेदेन इत्थमेव व्यवस्था एवं प्रकारिका व्यवस्था, एतत् प्रकारिका व्यवस्था, व्यवस्थायाम् अभेदेन विशेषणत्वं। तदा भावप्रकाशकारः वदति भो तदा इत्थमेव इति पदमेव व्यर्थं, थमु प्रत्ययः व्यर्थः एव, तदा इयमेव व्यवस्था इति उच्यताम्। अर्थात ग्रंथ पंक्ति कथम भवेत्, मतभेदेन इयमेव व्यवस्था, या व्यवस्था पश्य मृगो धावत इत्यत्र वर्तते मतभेदेन सा एव व्यवस्था पचति इत्यत्रापि स्यात्। अतः इत्थमेव यदि सामानाधिकरणेन व्यवस्था विशेषणं भवति तदा तु इयमेव व्यवस्था इति भट्टोजि दीक्षितेन वक्तव्यमासीत्। यदि वै अधिकरणेन अन्वयः अर्थात अनेन प्रकारेण व्यवस्था तदा मतभेदेन इति पदमेव व्यर्थम्। अनेन प्रकारेण व्यवस्था इति उच्यमाने यादृशः प्रकारः यादृशी रीतिः पश्य मृगो धावत् इत्यत्र तादृशी एव रीतिः अत्र प्रतीयते, तर्हि मतभेदस्य बोधः जातः एव। अतः इत्थमेव इति पदं व्यवस्थायां सामानाधिकरणेन वैयधिकरणेन वा विशेषणं भवितुं नार्हति। अतः इत्थमेव पदं कस्य विशेषणं तदा तत्र प्रतिपादितं। वस्तुतः अत्र ग्रन्थस्य अन्वयः एवं कार्यः, इत्थम एव मतभेदेन व्यवस्था, अर्थात इत्थमेव पदं मतभेदेन इति पदस्य विशेषणम्। अर्थात एतत् प्रकारकः यः मतभेदः तेन मतभेदेन व्यवस्था, अभेदेन अन्वयः क्रियताम्। अथवा अनया रीत्या अनेन प्रकारेण यः मतभेदः एतत् प्रकार हेतुकः यः मतभेदः तेन मतभेदेन व्यवस्था। अर्थात इत्थमेव इति पदं मतभेदेन इत्यत्र सामानाधिकरणेन वैयधिकरणेन वा विशेषणम् एवं रूपेण अस्य ग्रन्थस्य व्याख्यानं कार्यम्। अतएव व्यवस्था इत्यत्र विशेषणत्वम् इत्थमेव पदस्य नास्ति इति कृत्वा शब्दरत्नकारः इदानीं वक्ति इत्थमेव कर्मत्वभान विषये उक्त प्रकारेणैव, अर्थात कर्मत्वभान विषये उक्तः यः प्रकारः उक्तः यः मतभेदः तेन मतभेदेन व्यवस्था कर्तव्या। उक्तः प्रकारः कः वर्तते, शब्दाध्यारवादने संसर्गतया भानम् अर्थाध्यारवादने प्रकारतया भानम् एवमेव व्याख्यानम् अत्र कार्यम्। इत्थमेव अर्थात कर्मत्वभान विषये उक्त प्रकारेणैव इत्यर्थः। व्यवस्था, व्यवस्थार्थात सर्वसम्मतेति भावः। अर्थात शब्दाध्यारवादने संसर्गतया भानम् अर्थाध्यारवादने प्रकारतयापि भानम् मतभेदेन या व्यवस्था सा व्यवस्था सर्वसम्मता इति भावः। तदवत् प्रकृतेपि, तदवत् नाम अर्थात यादृशी मतभेदेन व्यवस्था पश्य मृगो धावत् इत्यत्र तादृशी एवं मतभेदेन व्यवस्था प्रकृतेपि, अर्थात अत्र पश्य मृगो धावति पचति पचति इत्यत्रापि तादृशी एव व्यवस्था भवति। प्रकृतेपि इत्यस्य व्याख्यानं कृतं
प्रकृतेपि अर्थात पश्य मृगो धावत् इत्यादो। पश्य मृगो धावत् इत्यत्रापि किं भवति? शब्दाध्यारवादने संसर्गतया अर्थाध्यारवादने प्रकारतया भाग तदवत् प्रकृतेपि भावः। इदानीं पक्षान्तरं वदति। वस्तुतस्तु तत्रापि संसर्गतैव घटपदे घटघटत्वयोः समवायस्यैव उपस्थितिपूर्वकं पृथग आकांक्षायाः अदर्शनेन अध्याहारस्य उक्तिसंभवाभावात्। अयं पक्षः अवश्यं श्रोतव्यः। इदानीं वदति वस्तुतः तत्रापि नाम पचति। पचति इत्यत्र यथा व्यवस्था भवति तदवत् प्रकृतेपि अर्थात् पश्य मृगो धावत् इत्यत्र। इदानीं वक्ति पचति इत्यत्र वस्तुतः संसर्गतैव कर्मत्वस्य भानं न तु प्रकारतया कर्मत्वस्य भानं। कुतः? एकः विषयः अत्र उपस्थापितः वर्तते। पश्यतु, घटपदे घटघटत्वयोः यः समवायः वर्तते सः समवायः शक्ति विषयत्वेपि प्रकारतया विशेष्यतया वा न भासते। अत्र ध्येयं घटपदस्य शक्तिः विशिष्टे वर्तते। तत्र विशिष्टे शक्तिर्नाम शक्ति विषयत्वं त्रिषु भवति। प्रकारे, विशेष्ये अथ च संसर्गे। अर्थात प्रकारे, विशेष्ये, संसर्गे त्रिषु अपि पदस्य यत्र शक्ति भवति तत्रैव विशिष्टे शक्तिरुच्यते। यथा घटपदस्य घटत्व विशिष्टे घटे शक्तिः। अर्थात घटपदस्य घटत्वेपि शक्ति, समवायेपि शक्ति, घटेपि शक्ति। अर्थात घटपदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विषयत्वं यथा घटे यथा घटत्वे तथैव समवायेपि वर्तते। किंतु समवायः प्रकारतया न भासते। प्रकारतया कस्य भानं भवति? इदानीं किम् आगतं? कश्चन पदार्थः अस्ति, पदजन्य प्रतीति विषयः कश्चन अस्ति। एतावता सः प्रकारतया भासते इति न, तावन् मात्रेण प्रकारत्वं न भवति। अपितु यस्य अर्थस्य पृथग उपस्थिति पूर्वकं पृथग उपस्थिति पूर्विका आकांक्षा भवति तत्र तस्य अर्थस्य कृते कश्चन संसर्गः अपेक्षते। तदा पृथग उपस्थिति पूर्वकं यदा आकांक्षा तदा तस्य अर्थस्य प्रकारत्वं भवति। पश्यतु, यथा नीलो घटः, नीलपदेन नीलत्व विशिष्टस्य अर्थस्य पृथग उपस्थितिः। नीलः इति उच्यमाने तत्र पदार्थान्तरस्य आकांक्षा भवति। अतः पृथग उपस्थिति पूर्विका आकांक्षा नील पदार्थ ज्ञानानन्तरं जायते। अस्य पदार्थस्य अन्वयी पदार्थः कः इत्याकारिका आकांक्षा भवति। अतएव नीलस्य प्रकारत्वं जायते। तदवत् समवायस्य पृथग उपस्थिति पूर्विका आकांक्षा नास्ति। यदि पृथग उपस्थितिरेव नास्ति तदा अस्य समवायस्य अन्वयी पदार्थः अन्यः कः इति आकांक्षा एव न जायते। अतः ईदृश्याः आकांक्षायाः अभावात् तत्र शब्दस्य अध्याहारः कर्तुमेव न शक्यते। एतावता समवायः तादृशस्थले कथमपि प्रकारतया न भासते, संसर्गतया एव भासते। तथैव पचति इत्यत्र किं भवति? कर्मत्वस्य पृथग उपस्थितिरेव नास्ति। यदा कर्मत्वस्य पृथग उपस्थितिर्नास्ति तदा अस्य कर्मत्वस्य अन्वयी पदार्थः अन्यः कः इति आकांक्षा एव न भवति। यदि ईदृशी आकांक्षा नास्ति चेत् तस्य कर्मत्वस्य कथमपि प्रकारत्वं वक्तुं न शक्यते। यथा घटपदेन घटत्व विशिष्टस्य घटस्य उपस्थितौ समवायस्य यद्यपि पदार्थत्वं पदजन्य शक्ति विषयत्वम् अस्ति किंतु पृथक उपस्थितिर्नास्ति। अतः पृथक उपस्थिति पूर्विका आकांक्षापि नास्ति इति कृत्वा तत्र समवायस्य सर्वदा संसर्गत्वमेव भवति, न कदापि प्रकारत्वं। तथैव पचति इत्यत्रापि प्रतीयमानं यत् कर्मत्वं तस्य कर्मत्वस्य पृथक उपस्थितिर्न भवति। यदि पृथक उपस्थितिर्नास्ति तदा पृथक उपस्थिति पूर्विका आकांक्षापि नास्ति। अतः प्रकारतया कर्मत्वस्य अन्वयः नास्ति।
अपितु कर्मत्वं पचतीत्यत्रापि संसर्गतया एव भासते। यथा घटपदे घटघटत्वयोः यः समवायः तस्य समवायस्य इव पचतीत्यत्रापि कर्मत्वं तावत् संसर्गतया एव भासते न तु प्रकारतया। तदेव भक्ति यत्र वस्तुतः तत्रापि नाम पचतीत्यत्रापि संसर्गतैव कर्मत्वस्य संसर्गता एव भवति सर्वस्मिन् पक्षे। कथं संसर्गता तदा वदति घटपदे घटघटत्वयोः समवायस्य इव उपस्थितिपूर्वकं पृथक आकांक्षायाः अदर्शनेन। यदि आकांक्षा नास्ति तदा शब्दस्य अध्याहारः वक्तुमेव न शक्यते, शब्दाध्यारः नैव संभवति इति कृत्वा तत्र कर्मत्वं तावत् समवायस्य इव सर्वस्मिन् पक्षे संसर्गतया एव भासते न तु प्रकारतया। एवं अत्र अन्यः पक्षः शब्दरत्नकृता हरिदीक्षितेन उपस्थापितः वर्तते। अतएव मूले लिखितम् अतएव नाम फलस्य कर्मत्वादेव। अर्थात पचति इत्यत्र विक्लित्य रूपं फलं व्यापारं प्रति भावनां प्रति कर्म भवति, कर्म कारकं भवति। विक्लित्य रूपस्य फलस्य कर्मत्वादेव तत्र अभेदेन अन्वयी यद विशेषणम् अस्तोकं तत्र द्वितीया विभक्तिर् जायते। यथा भीष्मं कटं कुरु इत्यत्र कट रूपे कर्मणि अभेदेन विशेषणं यत् भीष्मं भीष्म पदार्थः तद्वाचकात् द्वितीया भवति। तदवदेव विक्लित्य रूपं यत् कर्म तत्र भेदान्वयी यः अस्तोक पदार्थः तद्वाचकात् अस्तोक प्रातिपदिकात् द्वितीयायाः एकवचनं भवति। अतएव अस्तोकं पचति, अस्तोकं पाकः इत्यादयः प्रयोगाः साधुतां यान्ति। अतएव अर्थात फलस्य कर्मत्वादेव तृतीयेति। अतएव अन्यः अपि पक्षः मूले उक्तः शोभनं पचति इत्यादौ अतएव तत्समानाधिकरणे शोभनं पचति इत्यादौ द्वितीयैकवचनोत्पत्ति, अग्निष्टोमेन यजेत इत्यादौ तृतीयोत्पत्तिश्च। अत्र अग्निष्टोमेन यजेत अत्र यागस्य भावनायां करणत्वेन अन्वयः। यागः फलं धात्वर्थः करणं भवति। अत्र मतद्वयं वर्तते, भवतां कृते निवेदयामि। मीमांसकानां रीतिं स्वीकुर्मः तदा अत्र धात्वर्थः यागः प्रत्यार्थ भावनायां करणत्वेन अन्वेति, किन्तु तदस्माकं नैव अभिप्रेतम्। अतएव टीकाकारः अत्र वदन्ति अग्निष्टोमेन यजेत यद धात्वर्थः यागः फलं करणत्वेन भावनायाम् अन्वेति, किन्तु सा भावना नैव प्रत्ययवाच्या भावना अपितु धातुपस्थाप्या या भावना यह व्यापारः तस्मिन् व्यापारे तां भावनां प्रति यागस्य करणत्वम्। अतः यागः धात्वर्थः करणत्वेन अन्वेति, करणकारकं भवति। तस्मिन् करणकारके यागे अभेदेन अन्वितम् अत्र भवति अग्निष्टोम पदार्थः। अतः अग्निष्टोम पदार्थः करणकारकं तद्वाचकात् प्रातिपदिकात् योग्यत्वात् तृतीया जायते। अतएव अग्निष्टोमेन यजेत इत्यत्र तृतीया भवति। शोभनं पचति इत्यत्र धात्वर्थः विक्लित्य रूपं फलं धात्वर्थ भावनां प्रति कर्मत्वेन अन्वेति, अतः तत्समानाधिकरणे तत्र द्वितीया। अत्र यजधात्वर्थः फलं यागः भावनां प्रति करणत्वेन अन्वेति, करणकारकम्, अतः तत्र अभेदेन अन्वयी यद विशेषणं तत्र तृतीया भवति। किन्तु अत्र भावना मीमांसक मते प्रत्ययवाच्या, मनमते धातुवाच्या इति कश्चन भेदः वर्तते। किन्तु भट्टनागेशः अन्यदेव मतम् अत्र उपस्थापितवान् मञ्जूषायां। तन्मतम् एकस्मिन् दिने अस्माभिः प्रोच्यते अग्निष्टोमेन इत्यादिषु कथं तृतीया, यतो हि क्रिययोस्तावत् सम्बन्धद्वयम् अङ्गीकृतं तेन, क्रियाकर्मभावः क्रियाकर्तृभावश्च। एवं रीत्या विशिष्टं प्रतिपादनं, महत् प्रतिपादनं मञ्जूषायां नागेशेन कृतं वर्तते। तदेव तृतीयेति। तत्र तस्य करणत्वेन अन्वयादिति भावः। तत्र अर्थात् भावनायां तस्य धात्वर्थयागस्य फलस्य करणत्वेन अन्वयादिति भावः। मूले उक्तमासीत् दृष्टान्ते, एका पंक्तिरागता, न च दृष्टान्ते विशेष्य समर्पकात्
दार्ष्टान्तिके विशेषण समर्पकाच्च कर्मत्वादिवाचिकाया सुविभक्ते प्रयोगो अस्तु। इदानीम् एकः दृष्टान्तः, अपरस्तावत् दार्ष्टान्तिकः। दृष्टान्तः वर्तते शोभनं पचति, दार्ष्टान्तिकः वर्तते तावत् पश्य मृगो धावति पचति भवति। अत्र कथम् अयं दृष्टान्तः, कथं पश्य मृगो धावति दार्ष्टान्तिकः इति प्रश्नः आगच्छति। तदा वदति उभयवादिसम्मतं यद् भवति स दृष्टान्तः। अर्थात वादी प्रतिवादी च उभौ यन्मतं स्वीकुरुतः तन्मतं सिद्धान्तः दृष्टान्तः भवति। अतः अत्रापि किञ्चित् रहस्यमस्ति। पचत् इत्यस्य दृष्टान्तत्वं प्रतिपादितं ग्रन्थकर्त्रा। अर्थात् धात्वर्थः विक्लिप्तिरूपं फलं कर्मत्वेन व्यापारे भावनायाम् अन्वेति। अस्य दृष्टान्तता ग्रन्थकर्त्रा प्रतिपादिता। पश्य मृगो धावत् इत्यत्र धावनं दृशिक्रियायां कर्मत्वेन अन्वेति, किन्तु अस्य दार्ष्टान्तिकत्वं प्रतिपादितं। कथं? यथा मया उक्तं यन्मतम् उभयसम्मतं, तर्हि पचत् इत्यत्र विक्लिप्तिरूपस्य फलस्य भावनायाम् अन्वयः विशेषणता उभयवादिसम्मतः। नव्यनैयायिकैः धातोः फलव्यापारयोः खण्डशक्तिः अङ्गीक्रियते। अतः धात्वर्थस्य फलस्य भावनायां विशेषणत्वं नव्यैः नैयायिकैः गदाधर भट्टप्रभृतिभिः अङ्गीकृतमेव। अस्माकं वैयाकरणानामपि तादृशं मतम्। अत्र सामान्येन वैयाकरणपदम् उक्तं, किन्तु अत्र वैयाकरणपदं सामान्यं न देयम्। अतएव भैरवमिश्रेण प्रोक्तं चिरन्तनवैयाकरणैः, अर्थात् नव्यनैयायिकैः प्राचीनवैयाकरणैश्च धातोः फले व्यापारे च खण्डशक्तिः अङ्गीकृता। अतएव धात्वर्थः फलं धात्वर्थव्यापारं प्रति विशेषणं भवति। तत्र कर्मत्वेन अन्वयः इति अस्माकं मतं। तन्मते अनुकूलत्वसम्बन्धेन अन्वयः कर्मत्वम् आतिदेशिकम् इति अन्या कथा। किन्तु धात्वर्थफलव्यापारयोः परस्परं विशेष्य विशेषणभावः उभयसम्मतः। यथा प्राचीनाः वैयाकरणाः धात्वर्थयोः फलव्यापारयोः विशेष्य विशेषणभावम् अङ्गीकुर्वन्ति, तद्वदेव नव्याः वैयाकरणाः अपि फलव्यापारयोः धात्वर्थफलव्यापारयोः विशेष्य विशेषणभावम् अङ्गीकुर्वन्त्येव। अतएव तस्य दृष्टान्तता। किन्तु पश्य मृगो धावत् इत्यत्र धावनस्य दृशिक्रियायाम् अन्वयः सर्वसम्मतः नास्ति। अस्माभिः वैयाकरणैः मृगकर्तृकधावनस्य दृशिक्रियायां कर्मत्वसम्बन्धेन विशेषणता अङ्गीक्रियते, परन्तु नैयायिकैः धावनदर्शनयोः परस्परं क्रियाकर्मभावः सम्बन्धः नाङ्गीक्रियते। तद्वदेव पचति भवति इत्यत्र पाकक्रियायाः कर्तृत्वसम्बन्धेन विशेषणता अस्माभिः भवनक्रियायाम् अङ्गीक्रियते, नैयायिकैस्तावत् नाङ्गीक्रियते। अतः अत्र वैयाकरणसम्मतिर्वर्तते, किन्तु नैयायिकसम्मतिर्नास्ति इति कृत्वा पश्य मृगो धावति पचति भवति इत्यनयोः दार्ष्टान्तिकत्वं मूले प्रतिपादितं। पचति इत्यत्र फलव्यापारयोः विशेषविशेषणभावः उभयसम्मतः इति कृत्वा तस्य दृष्टान्तता सदृष्टान्तः इति प्रोक्तं। तदेव प्रतिपादयति इदानीं शब्दरत्नकारः। कथं दृष्टान्ते इति शोभनं पचति इत्यादौ तत्र नव्यनैयायिक वैयाकरणयोः उभयोरपि मते फलव्यापारयोः परस्परान्वयस्य सत्त्वेन तस्य दृष्टान्तत्वस्य औचित्यात्। अर्थात् पचति इत्यत्र फलव्यापारयोः अन्वयः उभयेषां सम्मतः वर्तते, अतः अस्य दृष्टान्तता। पुनः पश्य मृगो धावति धावनदर्शनयोर अन्वयस्य नैयायिका असम्मततया साध्यत्वेन न दृष्टान्तत्वमिति बोध्यम्। अर्थात् पश्य मृगो धावति इत्यत्र धावनदर्शनयोः परस्परं विशेषविशेषणभावः नैयायिकसम्मतः नास्ति। इदानीं युक्तया बहुभिः हेतुभिः
धावनदर्शनयोः विशेष्य विशेषणभावः साध्यः वर्तते इति कृत्वा अस्य दार्ष्टान्तिकता मूले प्रतिपादिता। पुनः पंक्तिरागता दार्ष्टान्तिके कुत्र पश्य मृगो धावति पचति भवति इत्यादौ। दार्ष्टान्तिके पश्य मृगो धावति पचति भवति इत्यादौ विशेषण समर्पकात् द्वितीया। तत्र पश्य मृगो धावति धावति इति विशेषण समर्पकम्। भो विशेषण समर्पकं कथम्? उपस्थितिस्तु भिन्ना भिन्ना भवति तदा उच्यते उपस्थिति काले यद्यपि विशेष्यत्वं किन्तु यदा अन्वय बोधकालः तदा तु विशेषण समर्पकत्वम् आगतम् इति कृत्वा विशेषण समर्पकादिति उक्तम्। यथा नीलो घट इत्यत्र यदा उपस्थितिः तदा नीलपदार्थस्य पृथक् उपस्थितिः, उपस्थितौ नीलस्य प्राधान्यं, पुनश्च उपस्थितौ घटस्य प्राधान्यं, किन्तु नीलो घट इति वाक्यात् नीला भिन्नः घटः या अभेद संबंधेन नील विशिष्टो घटः इति यदा बोधः भवति तदा नीलस्यापि विशेषणत्वम् आयाति। तद्वदेव पश्य मृगो धावति यदा पश्य इति क्रियायां दृशि क्रियायां धावति इत्यस्य अन्वयः शाब्दबोधः भवति तदा तु तत्र विशेषणता आगच्छति। अतएव विशेषण समर्पकादिति उक्तम्। एवञ्च अन्वय बोध काले इत्यादि अर्थात मूले यत्र लिखितमस्ति विशेषण समर्पकात् तस्य आदौ अन्वय बोध काले इति पदम योजनीयम्। अर्थात एवं ग्रंथ संगति भवति। का संगति? अत्र दाष्टान्तिके विशेषण समर्पकात् तर्हि आदौ इदं लेखनीयं दाष्टान्तिके अन्वय बोध काले विशेषण समर्पकात् तदा ग्रंथस्य संगति सम्यक् भवति इति हरिदीक्षितः वदति। दुरुपपादत्वात् एवञ्च तथा प्रयोग विलयः एव स्यादिति भावः। अर्थात मृगस्य यदा दृशि क्रियायां कर्मत्वेन अन्वयः तदा कर्मत्ववाचकात् मृग प्रातिपदिकात् द्वितीया स्यात्। भवता यदि उच्यते अप्रथमा सामानाधिकरण्यात् धावत् इत्यत्र सत्री प्रत्ययः तदा भवेन्न। धावन्तं मृगं पश्य इति वाक्यं साधु, किन्तु यद् वाक्यं भवति पश्य मृगो धावति तस्य वाक्यस्य विलयः एव स्यात्। इदञ्च वाक्यं भवति गतदिने मया प्रतिपादितं वाक्यद्वयमपि अभिप्रायभेदेन भाषायां प्रयुज्यते। यदा धावनं दर्शनीयं तदा पश्य मृगो धावति इति प्रयोगः, यदा मृगः दर्शनीयः तदा धावन्तं मृगं पश्य इति प्रयोगः। नैयायिकानां नये धावन्तं मृगं पश्य इदमेव वाक्यं सर्वदा स्यात्। पश्य मृगो धावति इति भाष्योक्तस्य वैयाकरणसम्मतस्य साधुवाक्यस्य विलयः एव स्यात्। अतः नैयायिकानां यन्मतं प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः तन्मतम् अस्माभिः वैयाकरणैः भाष्यानुसारिभिः न आदर्तव्यम् नैयायिकानां मतम्। अस्तु, एतावत्पर्यन्तम् अद्य अध्यापितं। पुनर्प्रायणस्वः प्रतिपदा वर्तते। प्रतिपदायां तिथौ भागवत कथा भवति। जूम माध्यमेन भवन्तः आगच्छन्तु। तत्र भागवतीं कथां श्रोष्यामः। तत्र वक्तारः भवन्ति महान्तः कथावाचकाः अस्माकं प्रियाः शिष्यकल्पाः नरोत्तमाः। स्वयं नरोत्तमः एव कथां करोति। अवश्यम् आगच्छन्तु। जूम माध्यमेन सा कथा तत्र प्रतिपदायाम् अष्टम्यां दिनद्वये सा कथा अस्माभिः सर्वैः संस्कृतानुरागिभिः श्रूयते। भवन्तः अपि तत्र आगच्छन्तु। भवतां तत्र स्वागतं। पुनरयं पाठः प्रायणस्वः न भवति, परश्वः अस्माभिः तथैव अग्रे अयं पाठः अस्माभिः सार्यते। अस्तु।